महोदय प्रारम्भं कृतवान् वा नटराज महोदय? भवतः ध्वनिं श्रोतुं न शक्नोमि. इदानीं श्रूयते वा? आमाम् इदानीं श्रूयते. ध्येयमन्त्रं पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं, संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरं, संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरं, हिन्दुधर्मं समाजं च पवित्रां संस्कृतं तथा संरक्षणनु कुर्याम विश्वं शान्ति समन्वितम्. सर्वेषां स्वागतम्. वर्गविवरणानि प्रतिदिनं नववादनतः सार्धनववादनपर्यन्तं मे प्री कान्फरेन्स् काल् माध्यमेन अमरकोश वनौषधिवर्गः इदानीं भवति. अष्टश्लोकान् शृणुमः, वयं शृणुमः. ध्वनिमुद्रणं त्रिवारं शृणुमः, म्यूट् मध्ये स्थित्वा अनुवदामः च. प्रतिश्लोके पदानि कानि कानि सन्ति इति पश्यामः. विशेष विभागः अद्यतन नास्ति, किन्तु श्वः अस्ति इति मन्ये. मङ्गलचरणं यस्य ज्ञानदया सिन्धोरगाधस्यानगा गुणाः सेव्यतामक्षयो धीराः सश्रियै सामृताय च. इदानीं श्लोकं प्रति गच्छामः. ग्रन्थिर्न पर्वपरुषी इन्द्रस्ते जनकः शरः नडस्तुभ मनः पोटगलोऽथो काशमस्त्रियाम्. पदच्छेदः इदानीं पश्यामः. इकारान्त पुल्लिङ्ग ग्रन्थिमूलशब्दस्य पदमस्ति ग्रन्थिः. नकारान्त नपुंसकलिङ्ग पर्वन् मूलशब्दस्य पदमस्ति पर्व. सकारान्त नपुंसकलिङ्ग मूलशब्द परुस् मूलशब्दस्य पदमस्ति परुः. अर्थः पर्यायमेव वंशादिग्रन्थिः. ग्रन्थि इत्युक्ते नाट् आङ्ग्लभाषां वदामि अहं. ब्रह्मग्रन्थी विभेदिनी इति ललितासहस्रनाम मध्ये वयं जानीमः. कारान्त पुल्लिङ्ग गुन्द्र मूलशब्दस्य पदमस्ति गुन्द्रः. अकारान्त पुल्लिङ्ग तेजनक मूलशब्दस्य पदमस्ति तेजनकः. अकारान्त पुल्लिङ्ग शर मूलशब्दस्य पदमस्ति शरः. अकारान्त पुल्लिङ्ग नड मूलशब्दस्य पदमस्ति नडः. अकारान्त पुल्लिङ्ग दमन मूलशब्दस्य पदमस्ति दमनः. अकारान्त पुल्लिङ्ग पोटगल मूलशब्दस्य पदमस्ति पोटगलः. अकारान्त पुल्लिङ्गं वा नपुंसकलिङ्गं वा पर्याय अर्थमेव. काश मूलशब्दस्य पदमस्ति काशः. एवं काशं काश मूलशब्दस्य पदमस्ति. इदानीं वयं पश्यामः उरुः इत्युक्ते एतत् सस्यः अस्ति. गुन्द्रः इत्युक्ते
एतत् औषध सस्यः अस्ति तेजनकः इत्युक्ते सस्यः अस्ति नडः इत्युक्ते नडः काशम् एतानि सर्वे वृक्षाणि किञ्चित् भेदमस्ति किन्तु पर्याय पदानि एव इन्द्रस्ते जनकः शरः नडस्तुभ मनः पोटगलोऽथो काशमस्त्रियाम्। ग्रन्थिर्न अपर्वपरुषी इन्द्रस्ते जनकः शरः नडस्तुभ मनः पोटगलोऽथो काशमस्त्रियाम्। काशम् इत्युक्ते रीड् आङ्ग्लभाषां वदामि ग्रासम् एकतरस्य ग्रासम् अस्ति। आकारान्त स्त्रीलिङ्ग मूलशब्दः इक्षुगन्धा अस्ति पदमपि इक्षुगन्धा अकारान्त पुल्लिङ्ग पोटगल मूलशब्दस्य पदमस्ति पोटगलः वयं दृष्टवन्तः पूर्वश्लोके अकारान्त पुल्लिङ्गं वा नित्य बहुवचनपदमस्ति बल्वज मूलशब्दः अस्ति बल्वज पदमस्ति बल्वजाः अकारान्त पुल्लिङ्ग रसाल मूलशब्दस्य पदमस्ति रसालः काशाम् इत्युक्ते एकतरस्य नडः रीड् नडः इत्युक्ते रीड् बल्वजाः अपि सुगन्ध रहित एकतरस्य नडः अकारान्त पुल्लिङ्ग रसाल मूलशब्दस्य पदमस्ति रसालः इक्षुः अर्थम् इक्षु उकारान्त पुल्लिङ्ग इक्षु मूलशब्दस्य पदमस्ति इक्षुः इक्षुः इत्युक्ते शुगर् केन् अरुङ्ग् अकारान्त पुल्लिङ्ग पुण्ड्र मूलशब्दस्य पदमस्ति पुण्ड्रः इदानीं पर्यायपदमेव इक्षुभेदः एतत् पदं रक्तवर्णस्य इक्षुः इत्युक्ते पुण्ड्रः अकारान्तपुल्लिङ्गमूलशब्दस्य पदमस्ति कान्तारकः एतदपि एकतरस्य इक्षुः अस्ति। पोटगलः रसाल इक्षुस्तद्भेदाः कुन्द्रकान्तारकादयः। पुनरेकवारं श्रुणुमः इक्षुगन्धा पोटगलः तुलसिभोन्नितु बल्बजाः रसान इक्षुस्तद्भेदाः कुन्द्रकान्तारकादयः। स्याद्वीरणं वीरतरं मूले स्योषीरमस्त्रियाम् अभयं नलदं सेव्यमृणालं जलाशयम्। इदानीं पश्यामः अकारान्त नपुंसक मूलशब्दपदमस्ति
वीरणम् मूलशब्द मूल वीरणमूलशब्दस्य पदमस्ति वीरणम्. अकारान्त नपुंसक वीरतर मूलशब्दस्य पदमस्ति वीरतरम्. एतौ पदौ पर्यायपदमेव. वीरणम् वीरणम् इत्युक्ते सुगन्धस्य औषधम् अस्ति खलु. अकारान्त पुंलिङ्गं वा नपुंसकलिङ्गं वा उषीर मूलशब्दस्य पदानि अस्ति पदौ अस्ति उषीरः उषीरम्. पर्यायपद पदानि एव वीरणमूलं वीरणमूलम् इत्युक्ते वेट्टिवेर् वृक्षमस्ति किल तस्य मूलं पर्यायपदानि एव. सर्वे सर्वाणि पदानि अकारान्त नपुंसकलिङ्ग पदानि एव. अभयं नलदं सेव्यम् अमृणालं जलाशयम्. अमृणालम् इत्युक्ते कर्कटा पोपि सीड् इत्युक्ते पुनर्शृणुमःरणं वीरतरम् मूले स्योषीरमस्त्रियाम् अभयं नलदं सेव्यमृणालं जलाशयम् स्याद्वीरणं वीरतरम् मूले स्योषीरमस्त्रियाम् अभयं नलदं सेव्यमृणालं जलाशयम्. वीरणम् चित्रं दृष्ट्वा अग्रे गच्छामः. लामज्जकं लघुलयम् अवदाहेष्टकापथे नडादयस्तृणङ्गर्मुते श्यामाकप्रमुखा अपि. इदानीं पश्यामः अकारान्त नपुंसकलिङ्ग मूलशब्दस्य लामज्जक मूलशब्दस्य पदमस्ति लामज्जकम्. अकारान्त नपुंसकलिङ्ग लघुलय मूलशब्दस्य पदमस्ति लघुलयम्. अकारान्त नपुंसकलिङ्ग अवदाह मूलशब्दस्य पदमस्ति अवदाहम्. अकारान्त नपुंसकलिङ्ग इष्टाकपथ मूलशब्दस्य पदमस्ति इष्टाकपथम्. एतानि पदानि सर्वे पर्यायपदमेव पदानि एव. वीरणमूलं वीरणमूलम् इत्युक्ते वयं दृष्टवन्तः वेट्टिवेर् वृक्षस्य मूलं. तृणम् अकारान्त नपुंसकलिङ्ग तृणमूलशब्दस्य पदमस्ति तृणम्. इदानीं वयं द्रष्टुं शक्नुमः वा एतत् वचनमस्ति वाल्मीकिरामायणश्लोकः अस्ति सुन्दरकाण्डमध्ये. तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता. जानकी माता रावणस्य अशोकवन मध्ये तस्य सम्भाषणं आरभ्य तृणम् एक ग्रासं स्थित्वा उक्तवती इति श्लोकं प्रसिद्धश्लोकम् अस्ति. पुनः शृणुमः. लामज्जकं लघुलयम् अवदाहेष्टकापथे नडादयस्तृणङ्गर्मुते श्यामाकप्रमुखा अपि. पुनः
पुनरेकवारं शृणुमः लामज्जकं लघुलयम् अवदाहेष्टकापथे नडादयस्तृणङ्गर्मुते श्यामाक प्रमुखा अपि अस्त्रीकुशं कुथोदर्भः पवित्रमथकतृणम् पौरसौगन्धिकजाम देवजघकरौहिषम् इदानीं पश्यामः गर्भः वयं सर्वे जानीमः कुशग्रासम् अस्ति अकारान्त पुंलिङ्गं वा अनुपुंलिङ्गं वा मूल कुशमूलशब्दस्य पदौ अस्ति कुशः एवं कुशम् अकारान्त पुंलिङ्ग कुत मूलशब्दस्य पदमस्ति कुतः अकारान्त पुंलिङ्ग दर्भ मूलशब्दस्य पदमस्ति दर्भः अकारान्त नपुंसकलिङ्ग पवित्रमूलशब्दस्य पदमस्ति पवित्रम् वयं सर्वे जानीमः दर्भः एवं कुशः पवित्रम् अपि वयं जानीमः कुतः पर्यायपदमेव अग्रे गच्छामः अकारान्त नपुंसक कतृण मूलशब्दस्य पदमस्ति कतृणम् अकारान्त नपुंसकलिङ्ग पौर मूलशब्दस्य पदमस्ति पौरम् कतृणम् इत्युक्ते रोहिशाख्य तृणविशेषः इत्युक्ते विशेषतया सुगन्धं रहित ग्रासम् अकारान्त नपुंसकलिङ्ग सौगन्धिक मूलशब्दस्य पदमस्ति सौगन्धिकम् अकारान्तक नपुंसकलिङ्ग द्याम मूलशब्दस्य पदमस्ति द्यामम् अकारान्त नपुंसकलिङ्ग देवजघ मूलशब्दस्य पदमस्ति देवजघकम् तृणविशेषः अर्थमे पर्यायमेव अकारान्त नपुंसकलिङ्ग मूलशब्द रौहिष मूलशब्दस्य पदमस्ति रौहिषम् रौहिषम् इत्युक्ते सुगन्धं रहित सुगन्धरहित ग्रासम् पुनरेकवारं श्रीकुशं कुथोदर्भः पवित्रमथकतृणम् पौरसौगन्धिकजाम देवजघकरौहिषम् स्त्रीकुशं कुथोदर्भः पवित्रमथकतृणम् पौरसौगन्धिकजाम देवजघकरौहिषम् अग्रे गच्छामः छत्रातिच्छत्रपालघ्नौ बालातृणकभूस्तृणे शष्पं बालतृणं घासः यवसं तृणमार्जुनम् इदानीं पश्यामः आकारान्त स्त्रीलिङ्ग मूलशब्द छत्रा मूलशब्दस्य पदमस्ति छत्रा अकारान्त पुंलिङ्ग अतिच्छत्र मूलशब्दस्य पदमस्ति अतिच्छत्रः अकारान्त पुंलिङ्ग पालग्न मूलशब्दस्य पदमस्ति पालग्नः एतानि पदानि सर्वे पर्यायपदमेव जलजतृणविशेषः पश्यामः अतिच्छत्रः इत्युक्ते एतः मालातृणकम् अकारान्त नपुंसकलिङ्ग मालातृणक मूलशब्दस्य पदमस्ति मालातृणकम् अकारान्त नपुंसकलिङ्ग भूस्तृण मूलशब्दस्य पदमस्ति भूस्तृणम् एतौ पदौ पर्यायपदमेव तृणविशेषः विशेषतरस्य तृणः तृणम्
तृणमस्ति. अकारान्त नपुंसकलिङ्ग षष्ट मूलशब्दस्य पदमस्ति षष्टम्. अकारान्त नपुंसकलिङ्ग बालतृण मूलशब्दस्य पदमस्ति बालतृणम्. एतौ पदौ पर्यायपदानेव अर्थम् अस्ति नूतनतृणम्. नूतनतृणम् इत्युक्ते फ्रेश् ग्रास् ग्रासम्. अकारान्त पुल्लिङ्ग घास मूलशब्दस्य पदमस्ति घासः. गवादिवक्षय तृणम्. अकारान्त नपुंसकलिङ्ग यवस मूलशब्दस्य पदमस्ति यवसम्. एतौ पदौ पर्यायपदमेव गवादि भक्ष्य तृणम्. अकारान्त नपुंसकलिङ्ग तृण मूलशब्दस्य पदमस्ति तृणम्. अकारान्त नपुंसकलिङ्ग अर्जुन मूलशब्दस्य पदमस्ति अर्जुनम्. अर्जुनम् इत्युक्ते श्वेतवर्णः वर्णस्य तृणम्. पुनः शृणुमः. छत्रातिच्छत्रपालघ्नौ बालातृणकभूस्तृणे षष्पं बालतृणं घासः यवसं तृणमार्जुनम्. प्रश्नमः. छत्रातिच्छत्रपालघ्नौ बालातृणकभूस्तृणे षष्पं बालतृणं घासः यवसं तृणमार्जुनम्. क्रीडामः. तृणानां संहति स्त्रिण्या नड्या तु नडसंहतिः तृणराजा वयस्कालः नालिकेरस्तुलाङ्गली. इदानीं पश्यामः. अवकारान्त त्रिलिङ्ग तृण्या मूलशब्दस्य पदमस्ति तृण्या. आकारान्त स्त्रीलिङ्ग नड्या मूलशब्दस्य पदमस्ति नड्या. एतौ पदौ तृणसमूहः एवं नडसमूहः अर्थः अस्ति. समूहः इत्युक्ते कलेक्षन् और् बेड् ग्रास् बेड् आङ्ग्लभाषां वदामि चेत् नडः इत्युक्ते रीड्. नडसमूहः नड्या. अकारान्त पुल्लिङ्ग मूल तृणराजाह्वय मूलशब्दस्य पदमस्ति तृणराजाह्वय. अकारान्त पुल्लिङ्ग ताळमूलशब्दस्य पदमस्ति ताळः. अकारान्त पुल्लिङ्ग नाळिकेर मूलशब्दस्य पदमस्ति नाळिकेरः. ताळवृक्षः ताळवृक्षः इत्युक्ते इदानीं वयं पश्यामः द्रष्टुं शक्यते वा तालः इत्युक्ते पाम् ट्री. वयं सर्वे जानीमः नाळिकेरः इत्युक्ते कोकोनट्. नाळिकेरः एवं लाङ्गली एतौ पदौ पर्यायपदमेव. पुनः शृणुमः. तृणानां संहति स्त्रिण्या नड्या तु नडसंहतिः तृणराजा वयस्कालः नालिकेरस्तुलाङ्गली. तृणानां संहति स्त्रिण्या नड्या तु नडसंहतिः तृणराजा वयस्कालः नालिकेरस्तुलाङ्गली. भोन्ता तु पूगः क्रमुकः भुवाकः खपुरोऽस्यतो फलमुद्वेगमेते च हिंसालस हितास्त्रयः. इदानीं पश्यामः. आकारान्त स्त्रीलिङ्ग मूलश गोण्टा मूलशब्दस्य पदमस्ति गोण्टा. अकारान्त पुल्लिङ्ग पूग मूलशब्दस्य पदमस्ति पूगः.
अकारान्त पुल्लिङ्ग क्रमुकमूलशब्दस्य पदमस्ति क्रमुकः, अकारान्त पुल्लिङ्ग गुवाकमूलशब्दस्य पदमस्ति गुवाकः, अकारान्त पुल्लिङ्ग कपुर मूलशब्दस्य पदमस्ति कपुरः। एतानि पदानि सर्वे पर्यायपदमेव, अर्थम् अस्ति, अर्थः अस्ति क्रमुकवृक्षः। क्रमुकः इत्युक्ते क्रमुक इत्युक्ते बीटल् नट्। तमिळ् भाषां कमुकु एतः पदम् अस्ति, एतत् पदमस्ति पर्यायपदमेव। ताळ क्रमुकफलम् अकारान्त नपुंसक उद्वेग मूलशब्दस्य पदमस्ति उद्वेगम्, अकारान्त पुल्लिङ्ग हिन्ताळ मूलशब्दस्य पदमस्ति हिन्ताळः। इत्युक्ते हिन्ताळक इत्युक्ते ताळभेदः, हैमवर्णस्य ताळः ताळवृक्षः इति अहं मन्ये। ताळवृक्षः इत्युक्ते पाम् ट्री, वयं सर्वे दृष्टवन्तः। पुनः शृणुमः। भोन्ता तु पूगः क्रमुकः गुवाक कपुरोऽस्यतो फलमुद्वेगमेते च हिन्तालस हितास्त्रयः। पुनरेकवारं शृणुमः। भोन्ता तु पूगः क्रमुकः गुवाक कपुरोऽस्यतो फलमुद्वेगमेते च हिन्तालस हितास्त्रयः। इदानीं श्लोकं वदामि, विरमामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वेषां धन्यवादः। धन्यवादः महोदय।